संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने कुछ विशिष्ट क्रियापदों के एक वचन तथा बहुवचन रूपों का अभ्यास किया। इस पाठ के आरंभ में हम उनकी पुनरावृत्ति करेंगे। बाद में एक नवीन पाठ बिंदु को भी हम यहाँ सीखेंगे। नमो नमः। नमो नमः। सर्वेषां भवतां स्वागतम्। बहुदिनेभ्यः वयं संस्कृत अभ्यासं कुर्वन्तः स्मः। भवन्तः इदानीं बहून् विषयान् ज्ञातवन्तः एव, तथापि ततः अग्रिमम् अभ्यासम् इदानीं कुर्मः। पूर्वतनपाठे वयं क्रियापदानाम् एकवचनरूपाणां बहुवचनरूपाणां च अभ्यासं कृतवन्तः। परिवर्तन अभ्यासमपि कृतवन्तः। आरम्भे तस्य पुनः स्मरणं कुर्मः। अहम् एकवचनवाक्यं वदामि, भवन्तः बहुवचनरूपेण परिवर्तनं कुर्वन्तु। यथा शिक्षकः पाठं पाठयति, शिक्षकाः पाठं पाठयन्ति, तथा परिवर्तनं करणीयम्। पाचकः पाकं करोति, पाचकाः पाकं कुर्वन्ति। महिला गीतं गायति, महिलाः गीतं गायन्ति। बालः कन्दुकेन क्रीडति, बालाः कन्दुकेन क्रीडन्ति। सैनिकः शस्त्रं गृह्णाति, सैनिकाः शस्त्रं गृह्णन्ति। शिशुः रोदिति, शिशवः रुदन्ति। अहं संस्कृतं जानामि, वयं संस्कृतं जानीमः। अहं पुस्तकं ददामि, वयं पुस्तकं दद्मः। अहं कन्दुकं गृह्णामि, वयं कन्दुकं गृह्णीमः। भवन्तः क्रियापदानां बहुवचनरूपाणि सम्यक् ज्ञातवन्तः। इदानीम् एकवारं वयं सर्वेपि एकम् एकं वाक्यं वदामः। तत्र वाक्ये बहुवचनरूपाणि भवेयुः। भवान् आरम्भं करोतु। वयं वैद्यालयं गच्छामः। उत्तमम्। ते कार्यालयं गच्छन्ति। धीवराः समुद्रे मीनं गृह्णन्ति। उत्तमम्। मातरः भिक्षुकाय धनं ददति। इदानीं भवती वदतु। वयं क्रीडितुं गच्छामः। ताः अत्र आगच्छन्ति। वयं शालां गच्छामः। बालिकाः सम्यक् पठन्ति। छात्राः नृत्यं कुर्वन्ति। बहु समीचीनं। वयम् इदानीम् अग्रिमम् अभ्यासं कुर्मः। श्लोकः एवमस्ति। वने चरामो वसुचाह रामः, नदीस्तरामो न भयं स्मरामः। इतीरयन्तोऽपि वने किराताः, मुक्तिं गताः रामपदानुषङ्गात्। श्लोकस्य अर्थः एवमस्ति। केचन किराताः अरण्ये सञ्चारं कुर्वन्ति स्म। ते परस्परं वाक्यानि वदन्ति। किमिति? वने चरामः, वयं वने चरामः, सञ्चारं कुर्मः। वसुचाह रामः, वसु धनम् आनयामः। नदीस्तरामः,
मध्ये मध्ये नद्यः सन्ति, नदीः तरामः, न भयं स्मरामः, अस्माकं भयमेव नास्ति, भयं न स्मरामः इति किराताः उक्तवन्तः। किन्तु एतेषु सर्वेषु क्रियापदेषु रामः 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 इत्यासीत्। यथा चा रामः चरामः, एवमेव चाह रामः, अत्र तरामः, स्मरामः, सर्वत्र रामः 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 इत्यस्ति। अज्ञानेनापि रामशब्दम् उक्तवन्तः, अतः किराताः मुक्तिं प्राप्तवन्तः इति एकं पद्यमस्ति। अस्मिन् पद्ये पश्यन्तु, क्रियापदानां बहुवचनरूपाणि बहूनि सन्ति। कुत्र कुत्र? वने चरामः, चरामि चरामः, वसु चाहरामः, च आहरामः चाहरामः, नदीः किमस्ति? नदीः तरामः, न भयं, एवं बहूनि क्रियापदानि अत्र सन्ति। सर्वेषां बहुवचनरूपाणि अत्र सन्ति। भवतु, इदानीं वयम् अन्यम् एकम् अंशं जानीमः। विनयः विद्यालयं गच्छति, पाठं पठति। विनयः विद्यालयं गत्वा पाठं पठति। ऋषिः वनं गच्छति, तपः करोति। ऋषिः वनं गत्वा तपः करोति। गत्वा, पठित्वा, लिखित्वा, त्वा प्रत्ययान्तानि रूपाणि। वयं पूर्वतनपाठे तेषाम् अभ्यासं कृतवन्तः एव, तथापि इदानीम् एकवारं स्मरामः, एकम् अभ्यासं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः योजयित्वा एकं वाक्यं वदन्तु। मध्ये त्वा प्रत्ययान्तं रूपं भवेत्। यथा सः विद्यालयं गच्छति, पाठं पठति। सः विद्यालयं गत्वा पाठं पठति। भवती वदतु, बालिका फलं खादति, जलं न पिबति। बालिका फलं खादित्वा जलं न पिबति। उत्तमम्। अहं श्लोकं पठामि, अर्थं जानामि। अहं श्लोकं पठित्वा अर्थं जानामि। सा पुस्तकं पठति, भोजनं करोति। सा पुस्तकं पठित्वा भोजनं करोति। ते चित्रं पश्यन्ति, आनन्दम् अनुभवन्ति। ते चित्रं दृष्ट्वा आनन्दम् अनुभवन्ति। भवन्तः गीतं शृण्वन्ति, चायं पिबन्ति। भवन्तः गीतं श्रुत्वा चायं पिबन्ति। पितामहः रामायणं पाठयति, अर्थं वदति। पितामहः रामायणं पाठयित्वा अर्थं वदति। छात्रः चिन्तयति, उत्तरं लिखति। छात्रः चिन्तयित्वा उत्तरं लिखति। माता पुत्रं ताडयति, दुःखम् अनुभवति। माता पुत्रं ताडयित्वा दुःखम् अनुभवति। भवन्तः बहूनि क्त्वान्तरूपाणि ज्ञातवन्तः। केषाञ्चित् धातूनां क्त्वान्तरूपेषु किञ्चित् परिवर्तनं भवति। यथा वदति इत्यस्य रूपं भवति उदित्वा इति। यथा छात्रः उत्तरं वदति, उपविशति। छात्रः उत्तरम् उदित्वा उपविशति। श्रीमन् उक्त्वा इति खलु? उत्तमः प्रश्नः। उक्त्वा इत्यपि एकं रूपम् अस्ति, परन्तु तत्र अन्यः धातुः वदति इत्यस्य न, अन्यदेकं वक्ति इत्यस्ति।
वक्ति इत्यस्य उक्त्वा इति रूपम्, वदति इत्यस्य उदित्वा इति रूपम्, वक्ति इत्यस्य उक्त्वा इति रूपम्। परन्तु एतयोः अर्थः समानः, अर्थे कोऽपि भेदः नास्ति। अतः लोके कदाचित् वदति इत्यस्य उक्त्वा इति त्वान्तं रूपं वदन्ति चेदपि अर्थभेदः नास्ति किल, अतः अङ्गीकुर्मः। अन्यथा वस्तुतः रूपं तु वदति इत्यस्य उदित्वा इति। इदानीम् उदित्वा इत्यस्य प्रयोगं कृत्वा केचन एकम् एकं वाक्यं वदन्तु। भवान् वदतु। अहं सत्यम् उदित्वा सत्यवान् भवामि। उत्तमम्। अहं सुभाषितम् उदित्वा अन्यान् सन्मार्गे नयामि। बहु समीचीनं। भवान्। दुष्टाः दुर्वचनानि उदित्वा सन्तोषम् अनुभवन्ति। बहु समीचीनं। भवान्। अहं कथाम् उदित्वा बालान् तोषयामि। अन्यदपि रूपं तादृशमस्ति, वदामि। अहं वाक्यद्वयं वदामि, भवान् एकं वाक्यं वदतु। सः धनं ददाति, पुस्तकम् आनयति। सः धनं दत्त्वा पुस्तकम् आनयति। धनं दत्त्वा पुस्तकम् आनयति। अत्र एकः विशेषः अस्ति। ददाति इत्यस्य त्वान्तं रूपं यदा लिखामः, दत्त्वा, तकारः द्विवारं लेखनीयः। दत्त्वा, धनं दत्त्वा पुस्तकम् आनयति, तकारः द्विवारम् अस्ति। ज्ञातम्? इदानीं दत्त्वा इत्यस्य उपयोगं कृत्वा कानिचित् वाक्यानि वदन्तु। कृपया नारिकेलफलं दत्त्वा आगच्छतु। उत्तमम्। माता धनं दत्त्वा मालाम् आनयति। लक्ष्मीः धनं दत्त्वा पुष्पम् आनयति। बालः भावचित्रं दत्त्वा आगच्छति। एवमेव पचति इत्यस्य पक्त्वा इति रूपं भवति। पचति पक्त्वा। नृत्यति नर्तित्वा इति रूपं भवति। नृत्यति नर्तित्वा। एतानि किञ्चित् विशिष्टरूपाणि। इदानीम् एतयोः उपयोगं कृत्वा वाक्यानि वदन्तु। पक्त्वा, भवान् वदतु। माता पाकं पक्त्वा परिवेशयति। उत्तमम्। भवान्। धनिकस्य पाचकः पक्त्वा दरिद्रेभ्यः ददाति। समीचीनं। नर्तित्वा, भवती वदतु। रमा नर्तित्वा सन्तोषम् अनुभवति। समीचीनं। भवती। शालिनी नर्तित्वा पारितोषकं स्वीकरोति। बहु समीचीनं। त्वा प्रत्ययान्त के बारे में हमने पूर्व पाठ में ही जानकारी प्राप्त किया है। जब एक ही व्यक्ति एक साथ दो काम करता है, तब पहले किए जाने वाले क्रियापद के साथ ही त्वा प्रत्यय का प्रयोग होता है। कुछ धातुओं के त्वा प्रत्ययान्त रूप में थोड़े परिवर्तन होते हैं। इन परिवर्तनों को हम ध्यानपूर्वक यहाँ देखेंगे। केषुचित् सन्दर्भेषु वयम् एकत्र एव द्वयोः रूपयोः उपयोगं कुर्मः। यथा अहं कार्यं कृत्वा कृत्वा श्रान्तः। कार्यं कृत्वा कृत्वा श्रान्तः। बसवराजः सम्यक् भोजनं कृत्वा कृत्वा स्थूलः अभवत्। एतादृशवाक्यानि। अहं चलच्चित्रं दृष्ट्वा दृष्ट्वा शिरोवेदनां प्राप्तवान्। द्वयोः प्रयोगः भवति। भवन्तः एतादृशवाक्यानि वदन्ति वा?
भवान् वदतु। मद्यपानी मद्यं पीत्वा पीत्वा मृतवान्। हा, समीचीनं। भवान्? अहं गर्धवस्य गीतं श्रुत्वा श्रुत्वा आनन्दम् अनुभूतवान्। समीचीनं। न्यायालये अधिवक्ता प्रश्नं पृष्ट्वा पृष्ट्वा उत्तरं प्राप्नोति। बहु समीचीनं। बालकः पठित्वा पठित्वा शयनं करोति। आरक्षकः चोरं ताडयित्वा ताडयित्वा श्रान्तः। रमा हास्यप्रसङ्गं स्मृत्वा स्मृत्वा हसितवती। समीचीनम्। अहं नृत्यं दृष्ट्वा दृष्ट्वा अभ्यासं कृतवती। दृष्ट्वा दृष्ट्वा एव अभ्यासं कृतवती। अहं भगवद्गीतां श्रुत्वा श्रुत्वा अभ्यासं कृतवती। कला स्मृत्वा स्मृत्वा उत्तरं लिखति। वयम् इदानीम् एकं सुभाषितं शृणुमः। विद्या विवादाय धनं मदाय शक्ति परेषां परिपीडनाय खलस्य साधो विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय विद्या विवादाय धनं मदाय शक्ति परेषां परिपीडनाय खलस्य साधो विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय खलस्य साधो विपरीतमेतत् खलस्य साधो विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय ज्ञानाय दानाय च रक्षणाय। सुभाषितस्य अर्थः एवम् अस्ति। लोके दुर्जनाः अपि विद्यां सम्पादयन्ति, धनं सम्पादयन्ति, शक्तिमपि सम्पादयन्ति। एवमेव सज्जनाः अपि विद्यां धनं शक्तिं च सम्पादयन्ति। किन्तु तेषु कः कस्य निमित्तं तस्य उपयोगं करोति एतत्तु चिन्तनीयम्। दुर्जनाः विद्यायाः उपयोगं विवादाय कुर्वन्ति, धनस्य उपयोगं मदाय कुर्वन्ति, शक्तेः उपयोगं अन्येषां दुर्बलानां पीडनाय स्वीकुर्वन्ति। परन्तु सज्जनाः ये सन्ति ते एतद् विपरीततया व्यवहारं कुर्वन्ति। तेषां विद्या ज्ञानाय भवति। तैः संगृहीतं धनं यदस्ति तद् दानाय उपयुक्तं भवति। एवमेव तैः सम्पादिता या शक्तिः अस्ति तस्याः उपयोगः अन्येषां दुर्बलानां रक्षणाय एव भवति। एषः एव सत्पुरुषाणां विशेषः। दुष्ट व्यक्ति की विद्या विवाद के लिए होती है, उसका धन उसके अहंकार प्रदर्शन के लिए होता है तथा उसका बल केवल दूसरों को पीड़ा देने के लिए ही होता है। इसके ठीक विपरीत सज्जन पुरुष की विद्या ज्ञानार्जन के लिए तथा उनका धन दान के लिए तथा उनकी शक्ति दूसरों की रक्षा करने के लिए होती है।
पूर्वं कस्मिंश्चित् अरण्ये केचन चोराः आसन्। ते एकस्मिन् कुटीरे निवासं कुर्वन्ति स्म। लुण्ठनं, घर्षणं, हननम् इत्यादीनि बहूनि पापकार्याणि ते कुर्वन्ति स्म। तेन मार्गेण यदि केऽपि गच्छन्ति तान् आनीय मारयित्वा धनं सङ्गृह्णन्ति स्म। कदाचित् महाराजः एतां वार्तां ज्ञातवान्। सः भटान् प्रेषितवान्। बहवः भटाः आगतवन्तः, चोराणां निग्रहणं कृतवन्तः। तान् राजधानीं नीत्वा कारागारे स्थापितवन्तः। कदाचित् कश्चन साधुः तत् अरण्यम् आगतवान्। सः कुटीरं दृष्टवान्। रिक्तः कुटीरः आसीत्। तत्र एव वासं कृतवान्। ध्यानमपि सः तत्र कृतवान्। कानिचित् दिनानि अतीतानि। वर्षाकालः आसीत्। एकस्मिन् दिने तेन मार्गेण कश्चन युवकः पत्न्या सह आगच्छन् आसीत्। तदा वृष्टिः अपि आसीत्। सः वृष्टितः रक्षणं प्राप्तुं तं कुटीरम् आगतवान्। तौ कुटीरं प्रविष्टवन्तौ। साधुः तपः कुर्वन् आसीत्। सः नेत्रे उन्मील्य दृष्टवान्। किञ्चित् कालानन्तरं साधोः मनसि विकारः उत्पन्नः। सः चिन्तितवान्, कथमपि एषा युवकस्य पत्नी मया वशीकर्तव्या इति सः चिन्तितवान्। किञ्चित् कालानन्तरं वृष्टिः शान्ता अभवत्। युवकः पत्न्या सह ततः प्रस्थितवान्। यदा तौ आश्रमतः 10-15 पदानि अग्रे गतवन्तौ तदा साधुः कुटीरे एव स्थित्वा आक्रोशं कृतवान्। तिष्ठताम्, नो चेत् अहं वधं करिष्यामि। एवम् उक्त्वा सः छुरिकां गृहीत्वा तयोः समीपम् आगतवान्। युवकस्य महत् आश्चर्यम् अभवत्। एषः साधुवेषधारी कश्चन चोरः स्यात् इति सः चिन्तितवान्। किन्तु तावता साधोः मनः परिवर्तनं जातम्। सः अहं किमर्थम् एवं व्यवहारं कृतवान् इति न ज्ञातवान्। युवकस्य क्षमा प्रार्थनां कृत्वा गच्छताम् इत्युक्त्वा ततः प्रतिनिवृत्तः। युवकः पत्न्या सह अग्रे गतवान्। किन्तु यदा साधुः पुनः कुटीरं प्रविष्टवान् पुनरपि तस्य मनः परिवर्तनम् अभवत्। सः इतः एव पुनः आक्रोशं कृतवान्। कुत्र गच्छतः? तत्रैव तिष्ठताम्, अहम् इदानीं भवतोः मारणं करोमि इति वदन् पुनरपि तत्र धावितवान्। इदानीं युवकस्य युवत्याः महत् आश्चर्यं जातं। किं करणीयम् इति अज्ञात्वा तौ तत्र एव स्थितवन्तौ। परन्तु इदानीमपि तथैव जातम्। यदा साधुः तयोः समीपं गतवान् तस्य मनः पुनः स्वस्थमभवत्। किमर्थं मम मनसि एवं विचारपरिवर्तनं भवति इति सः तं युवकमेव पृष्टवान्। वस्तुतः युवकः समीपग्रामे निवसति स्म। सः तस्य कुटीरस्य इतिहासं जानाति स्म। तदर्थं सः युवकः उक्तवान्, साधो, एतस्य कारणम् अहं जानामि। भवान् यस्मिन् कुटीरे निवसति तत्र पूर्वं चोराः आसन्।
लुण्ठाकाः आसन् ते सर्वदापि पापकार्याणि कुर्वन्ति स्म। अतः तेषां दुर्भावनाभिः सः कुटीरः पूर्णः अस्ति। अतः यदा भवान् कुटीरस्य अन्तः तिष्ठति तदा भवतः मनः अपि कलुषितं भवति इति। युवकस्य वचनं श्रुत्वा साधुः तद् सत्यम् इति ज्ञातवान्। अनुक्षणमेव सः तं कुटीरं परित्यज्य तपः कर्तुम् अन्यत्र गतवान्। कथायाः अर्थं ज्ञातवन्तः खलु? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।